तस्य पदेन वाचामलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टिपसङ्ख्यानवति शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम व्याकरणस्य शरीरं परिनिष्ठितशास्त्रिकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रमारभ्य प्रगृह्यसंज्ञा प्रवृत्ता वर्तते। प्रगृह्यसंज्ञायाः किं प्रयोजनम् इत्युक्ते तत्र संध्यभावः अथवा प्रकृतिभावः तावत् तस्य संज्ञाकरणस्य प्रगृह्यसंज्ञाकरणस्य प्रयोजनम् इति उच्यते। एवं प्रक्रान्ते सूत्रकारः ईदूदे द्विवचनं प्रगृह्यम् अधसोमात् शे निपात एकाजनाङ् ओत् सम्बुद्धौ शाकल्यस्य तावनार्षे इत्युक्त्वा इदानीम् उञ उङ् इति सूत्रं रचयति। सूत्रकारस्य सूत्रं किम् इति चेत् उञ उङ् इति एकं सूत्रं। वस्तुतः इदानीं कौमुदीकाराणाम् अथवा अन्य काशिकाकाराणां च अभिप्रायः तथा नास्ति। एवं भाष्यकारस्यापि तथा अभिप्रायः नास्ति। सूत्रकारस्तावत् उञ उङ् इति एकं सूत्रं विरच्य प्रगृह्यसंज्ञां शास्ति। तत्र उञः इत्यस्य स्थाने उङ् इत्यस्य स्थाने उ इति सानुनासिकस्य ऊकारस्य दीर्घस्य आदेशं शास्ति। तत् कथं सिद्ध्यति, किं किं साध्यम् अस्माभिः, एतत् सर्वम् इदानीम् अवलोकनीयं भवति। पश्यामः। निपात प्रगृह्यम् ईदूदे द्विवचनं प्रगृह्यम् इत्यारभ्य निपात एकाजनाङ् ओत् समुद्धौ शाकल्यस्य तावनार्षे उञ उङ् इति सूत्रकारस्य सूत्रम्। उञ उङ् इति एकं सूत्रं सूत्रकारस्य। तथा सति किं भवति इति पश्यामः। यदि एको योगः तदा किं भवति? उञः उङ् इति इत्यत्र उञ इति षष्ठी, तत्स्थाने विधीयमानः ऊङ् उञः स्थाने ऊङ् स्यात्, स च प्रगृह्यसंज्ञः स्यात् शाकल्यस्य आचार्यस्य मतेन इति इत्येवं सूत्रार्थः स्यात्। प्रगृह्यसंज्ञा तावत् किं भवति पश्यन्तु। उञः स्थाने ऊङ् इति आदेशः भवति। किं किम् अनुवर्तते तत्र? उञ ऊङ् इत्यत्र शाकल्यस्य तावनार्षे इति अनुवर्तते। अनार्षे इतौ परतः शाकल्यस्य आचार्यस्य मतेन उञः स्थाने ऊङ् इति आदेशः भवति। इत्युक्ते शाकल्यस्य आचार्यस्य मतेन अयम् आदेशः विकल्पितो भवति इत्यर्थः भवति। अवगतं वा? अवगम्यते वा? आम्। उञः स्थाने ऊङ् शाकल्यस्य मतेन, शाकल्यस्य आचार्यस्य मतेन को अर्थः भवति? इदानीं शाकल्यस्य आचार्यस्य मतेन उञः स्थाने ऊङ् आदेशः, अन्येषाम् आचार्याणां मतेन तावत् ऊङ् आदेशः न, उञः स्थाने ऊङ् इति आदेशः सानुनासिकः आदेशः नास्ति इति। एवं च रूपाणां कति रूपं सिद्ध्यति नाम इदानीं रूपद्वयं सिद्ध्यति। एकं रूपं तावत् ऊङ् इति सानुनासिकः ऊकारः शाकल्यस्य मतेन, अन्येषाम् आचार्याणां मतेन किं रूपं भवति? उ इति भवति। किं किम् इष्यते इति चेत् विति इत्यपि इष्यते, वकारादेशोऽपि इष्यते, संज्ञाविकल्पः इष्यते, आदेशविकल्पः प्राप्नोति। उञः ऊङ् इति इत्यत्र उञ इति षष्ठी, तत्स्थाने नाम उञः स्थाने विधीयमानः ऊङ् इत्यादेशः शाकल्यस्य आचार्यस्य मतेन विकल्पितः स्यात्। प्रगृह्यसंज्ञा तावत् केन सूत्रेण भवति? निपात एकाजनाङ् इति नित्या प्राप्नोति सा संज्ञा। प्रगृह्यसंज्ञा नित्या प्राप्नोति। एकदा तस्य उञः ऊङ् इत्यादेशः, एकदा तावत् उ इत्येव ह्रस्वरूपः। एवं च उ इत्येकं रूपम्, ऊङ् इति अपरं रूपम्।
न तो एके योगे एकस्मिन् योगे किं न भवति एकस्मिन् योगे क्षम्यताम् एकस्मिन् योगे विति इति रूपं तृतीयं रूपं न सिद्ध्यति टङ्कणदोषः जातः न तो एकस्मिन् योगे विति इति तृतीयं रूपं न सिद्ध्यति तृतीयं विति इत्यपि रूपम् इष्टं भवति अस्माकं पदकाराः यदा उ इति वदन्ति तदा त्रिविधं तस्य उच्चारणं कुर्वन्ति ॐ इति विति उ इति इत्यपि एवं रूपत्रयम् इष्टं रूपद्वयमेव सिद्ध्यति एकस्मिन् योगे अतः सूत्रकारः किं करोति सूत्रकारस्य व्याख्यानं कुर्वन् वृत्तिकारः किं करोति इति चेत् योगविभागं करोति यद्ययम् एको योगः स्यात् उय ऊङ् इति यथा पठितं सूत्रकारेण ततः उयः इत्यस्य श्रुतेन आदेशेन सम्बन्धः स्यात् न तु प्रगृह्यसंज्ञया सा तु निपात एकाजनाङ् इति नित्या एव स्यात् शाकल्यश्रुतेन अनुवृत्त्या च आदेशे विकल्पिते रूपद्वयमेव स्यात् उ इति ऊङ् इति न तु विति तृतीयम् अतः विभज्य व्याचष्टे पदमञ्जरी मध्ये पंक्तयः एवं सन्ति यदि अयम् एको योगः स्यात् यदि इदं सूत्रम् एकमेव स्यात् उय ऊङ् इति एकमेव स्यात् यथा पठितं सूत्रकारेण ततः उयः इत्यस्य श्रुतेन आदेशेन सम्बन्धः स्यात् श्रुतेन आदेशेन सम्बन्धः स्यात् उयः ऊङ् उयः प्रगृह्य इति न भवति उयः ऊङ् इत्यनेन सम्बन्धो भवति उयः ऊङ् इति आदेशेन सम्बन्धः स्यात् न तु प्रगृह्यसंज्ञया इष्यते उयः प्रगृह्यसंज्ञा वा स्यात् ऊङ् स च प्रगृह्यसंज्ञः संज्ञको वा स्यात् इत्येवम् ऊङ् इत्यपि प्रगृह्यसंज्ञकः स च विकल्पितः उ इत्यस्यापि प्रगृह्यसंज्ञा सापि विकल्पिता एवम् इष्यते परं तथा न प्राप्नोति उयः इत्यस्य श्रुतेन आदेशेन सम्बन्धः स्यात् न प्रगृह्यसंज्ञया सा तु निपात एकाजनाङ् इति नित्या एव स्यात् शाकल्यश्रुतिः वर्तते खलु सा कुत्र सम्बध्यते इति चेत् शाकल्यश्रुत्यनुवृत्त्या च आदेशे विकल्पिते रूपद्वयं स्यात् उ इति ऊङ् इति न तु विधि इति तृतीयम् अतः विभज्य व्याख्यानं करोति विभज्य इत्युक्ते सूत्रं विभज्य सूत्रं भागं कृत्वा उयः इति एकं सूत्रम् ऊङ् इति अपरं सूत्रं कृत्वा व्याचष्टे उयः इति इदानीं सूत्रम् उयः इत्यस्य को अर्थः पठ्यताम् शाकल्यस्य इतौ इति वर्तते शाकल्यस्य इतौ शाकल्यस्य आचार्यस्य मतेन इतौ परतः किं भवति उयः प्रगृह्यसंज्ञा भवति इति सूत्रार्थः भवति शाकल्यस्य इतौ इति वर्तते उयः प्रगृह्यसंज्ञा भवति इतौ परतः शाकल्यस्य आचार्यस्य मतेन अवगतं वा आम् तेन शाकल्यस्य ग्रहणं किमर्थं कृतम् इति चेत् विभाषार्थं विकल्पेन संज्ञा यथा स्यात् इत्येवमर्थम् इदानीं प्रश्नः आयाति कोऽसो प्रश्नः ननु अत्र उयः इति षष्ठी विभक्तिः संज्ञाशास्त्रं कथं भवति यत्र प्रथमान्तं पदं यदा भवति तस्य संज्ञासंज्ञभावः एवं खलु अत्र तु षष्ठी विद्यते तर्हि उयः इति षष्ठी विभक्तिः प्रगृह्यम् इति प्रथमान्तेन कथं सम्बध्यते संज्ञासंज्ञभावः कथं सिद्ध्यति अनयोः इति प्रश्नः आयाति भवति वा एवम् उयः षष्ठी विभक्ति में है उसका आदेश प्रथमा विभक्ति में के साथ संबंध होना चाहिए प्रथमा विभक्ति यदि अगर इसको उयः इसको हम संज्ञा से हम संबंधित करते हैं उई ये जो निपात है इसको प्रगृह्य संज्ञा होती है और वो अनार्ष इति शब्द के परे रहते विकल्प से होती
इदं सूत्रं किमर्थम् आरब्धम् इति चेत् निपात एकाजनाङ् इत्यनेन नित्या प्राप्ता संज्ञा। सा संज्ञा अनार्ष इतौ परतः विकल्पेन यथा स्यात् इत्येवम् अर्थमिदं पृथक् उच्यते उयः इति। उयः इति सूत्रं वस्तुतः नापेक्षितमासीत्, परन्तु इतौ परतः विकल्पेन इष्यते संज्ञा। निपात एकाजनाङ् इत्यनेन तावत् नित्या सा संज्ञा प्राप्नोति स्म। तद्बाधनार्थम् उयः इति सूत्रं रचितम्। इदानीम् उयः उङ् इति सूत्रकारस्य षष्ठ्यन्तत्वेन निर्देशः वर्तते, षष्ठ्यन्ततया निर्देशः वर्तते। परन्तु यदि तस्य सूत्रस्य सूत्रकारोक्तस्य सूत्रस्य उयः उङ् इति सूत्रस्य यदि योगविभागः क्रियते तर्हि उयः इति एकं सूत्रम्, उङ् इति अपरं सूत्रम्। उयः इति षष्ठ्यन्तं सूत्रमिदं, षष्ठ्यन्तं पदं वर्तते तत्र। षष्ठ्यन्तस्य संज्ञापदेन प्रगृह्यम् इति संज्ञाबोधकपदेन कथं सम्बन्धः, कथं वा अन्वयः? इदानीं संज्ञासंज्ञिभावः कथं भवति, कुत्र भवति संज्ञासंज्ञिभावः इति चेत् यत्र प्रथमान्तेन निर्देशः भवति संज्ञापदस्य संज्ञिपदस्य च, तदा संज्ञासंज्ञिभावः सिद्ध्यति। अत्र उयः इति योगविभागः कृतः। तथा सति उयः इति षष्ठ्यन्तं पदं प्रगृह्यम् इति प्रथमान्तं पदं कथं संज्ञासंज्ञिभावः अनयोः इति प्रश्नः। अवगतं वा? तत्र समाधानं किमुच्यते? यद्यपि अत्र षष्ठी विभक्तिर्वर्तते तथापि स्वरूपमेव अस्य अर्थः, स्वरूपपदार्थकः अत्र षष्ठी, न तु सम्बन्धवाचिका षष्ठी इति व्याख्यास्यते। षष्ठी विभक्तिः कुत्र भवति? सम्बन्धद्योतनार्थं भवति खलु। सम्बन्धस्य द्योतनं षष्ठी करोति। अत्र षष्ठी किमर्थं प्रयुक्ता? अस्मिन् योगविभागे उयः इत्यस्य को अर्थः इति चेत् स्वरूपबोधनपरः, स्वरूपबोधनपरा इयं षष्ठी, न तु सम्बन्धवाचिका इति व्याख्यानं क्रियते। अवगतं वा? अतः अत्र उयः प्रगृह्य संज्ञा भवति, उञ् प्रगृह्य संज्ञको भवति इति नोक्तं, प्रगृह्य संज्ञः स्यात् इति नोक्तं, उयः प्रगृह्य संज्ञा भवति इत्युक्तं। पूर्वस्मिन् सूत्रे यदि पश्यन्ति भवन्तः तत्र प्रगृह्य संज्ञं स्यात् इति उक्तं भवति। सम्बुद्धिनिमित्तो यो ओकारः स शाकल्यस्याचार्यस्मतेन प्रगृह्य संज्ञो भवति, संज्ञः भवति। ओदन्तो यो निपातः स प्रगृह्य संज्ञो भवति इति बहुव्रीहि निर्देशः क्रियते। प्रगृह्य संज्ञः ओकारान्तो निपातः इतीवम्। अत्र कथं कृतम्? उयः प्रगृह्य संज्ञा भवति इति सूत्रार्थः वर्ण्यते। इदानीम् उञ् इत्यस्य प्रगृह्य संज्ञा भवति इत्यस्मिन् अर्थे उयः प्रगृह्य संज्ञा भवति इत्युक्तम्। इतौ परतः कदा? शाकल्यस्य आचार्यस्य मतेन। शाकल्यस्य इति किमर्थम् इति चेत् विभाषार्थं, विकल्पेन इयं संज्ञा यथा स्यात् इत्येवमर्थम् अत्र शाकल्यग्रहणं कृतम्। उ इति एकं रूपं। यदा शाकल्यस्य आचार्यस्य मतेन संज्ञा न भवति तदा किं रूपम्? इको एणचि विति, यणादेशः विति इति रूपम्। उ इति एकं रूपं, विति इति अपरं रूपम्। अवगतं वा? एतदनन्तरम् ऊ इति द्वितीयं सूत्रम्, उयः इति अनुवर्तते। उयः इतौ अनार्षे ऊम् इत्ययम् आदेशो भवति, दीर्घः अनुनासिकः। कस्य मतेन? शाकल्यस्य आचार्यस्य मतेन प्रगृह्य संज्ञश्च भवति।
किं किम् अनुवर्तते इदानीम् उञः इति अनुवर्तते, शाकल्यस्येतावनार्षे इति अनुवर्तते, प्रगृह्यम् इति च अनुवर्तते। उञः इति उञः ऊङ् शाकल्यस्याचार्यस्य मतेन अनार्षे इतौ प्रगृह्यम्। किं किम् अनुवर्तते? शाकल्यस्य अनार्षे इतौ प्रगृह्य और इतौ और उञः उञः ऊङ् भवति शाकल्यस्य आचार्यस्य मतेन कदा अनार्षे इतौ परतः प्रगृह्यं च। एतत् समुदितं वाक्यम् इदानीं भवति। उञः इतौ अनार्षे ऊङ् इत्ययम् आदेशो भवति, दीर्घः अनुनासिकः, शाकल्यस्य आचार्यस्य मतेन प्रगृह्यसंज्ञश्च भवति। अवगतं वा सूत्रार्थः? शाकल्यस्य ग्रहणं विभाषार्थम् इहापि अनुवर्तते। तेन त्रीणि रूपाणि। अस्य सूत्रस्य कति रूपाणि? अस्य सूत्रस्य तावत् रूपद्वयम्। ऊङ् इति अन्यत् विति इति। ऊङ् इति एकं रूपं, विति इति अपरं रूपं। पूर्वस्मिन् सूत्रे उ इति एकं रूपं, विति इति अपरं रूपम्। आहत्य कति रूपाणि? उ इति रूपाणि। उ इति, विति, ऊङ् इति। अस्मिन्नपि सूत्रे विति इत्येकं रूपं, पूर्वस्मिन् सूत्रेपि विति इत्येकं रूपम्। उ इति, ऊङ् इति, विति, एतत् रूपत्रयं साध्यमासीत्। अतः वृत्तिकारः अथवा भाष्यकारः एव किं कृतवान्? योगविभागं कृत्वा, योगविभागो नाम सूत्रविभागः, सूत्रं विभज्य व्याख्यानं करोति। एकमेव सूत्रं तद् विभज्य व्याख्यानं करोति। एक सूत्र को दो करके व्याख्या करते हैं। तो एवं च इष्टसिद्ध्यर्थं योगविभागोऽपि क्रियते। पूर्वं श्रुतमासीत् वा, ज्ञातमासीत् वा अयं विषयः? योगविभागं एक सूत्र को स्प्लिट करके दो सूत्र बनाते हैं। दो सूत्र बना के उससे हम दोषों को निवृत्त करते हैं। दोषः कः आसीत्? यदि एक एव योगः स्यात्, यदि एकं सूत्रं स्यात्, तदा रूपद्वयमेव सिद्ध्यति। उ इति एकं रूपम्, ऊङ् इति अपरं रूपम्। एतद्दोषवारणार्थं व्याख्याकारः किं करोति? सूत्रं विभज्य व्याख्यानं करोति, सूत्रविभागं करोति। विभक्ते सूत्रे किं भवति? एकस्मात् सूत्रात् रूपद्वयम्, उ इति, विति इति, अपरस्मात् सूत्रात् ऊङ् इति, विति इति। योगविभाग नहीं के तो उ इति वो रूप नहीं आएगा ना? उ इति और ऊ इति दोनों होंगे। विति जो वकार के साथ जो रूप है वो नहीं होता, यनादेश वाला जो रूप है। पर शाकल्यस्य आचार्यस्य मतेन आदेशः विकल्पितः स्यात्। एकवारम् आदेशः भवति, एकवारम् आदेशः न भवति। ऊकारादेशः, सानुनासिकः ऊकारादेशः एकवारं भवति, अन्यदा न भवति इति आदेशविकल्पः स्यात्। संज्ञाविकल्पः न स्यात्। इष्यते संज्ञाविकल्पोऽपि, संज्ञाविकल्पः अपि इष्यते, आदेशविकल्पः अपि इष्यते। एतदुभयं कथं सिद्ध्यति इति विचार्य वृत्तिकारः भाष्यकारश्च किं कृतवान्? ते योगविभागं कुर्वन्ति। योगविभागे कृते किं भवति? उयः प्रगृह्य संज्ञा भवति, विकल्पेन संज्ञाविकल्पः जातः। ऊङ् इति अत्रापि आदेशविकल्पः संज्ञाविकल्पश्च। एतेन आदेशः एकवारं भवति, एकवारं न भवति, संज्ञा चापि भवति, न च भवति
एवं रूपत्रयं सिद्ध्यति। अवगतं वा? महोदय, हा, यदि वयं योगविभागं कुर्मः चेत् अष्टाध्याय्यां तु एकः एव सूत्रः शिष्यते किल? अत्र तु उयः उयि इति सूत्रद्वयं दत्तमस्ति। सत्यम्। अष्टाध्यायी पाठः कथमस्ति इति चेत् उय ऊ इत्येकं सूत्रमेव अस्ति। एकं वा? अत्र तु हा, सूत्रद्वयम् अत्र परिष्करणादनन्तरं वृत्तिकारस्य दर्शनं भाष्यकारे तथा पाठं दृष्ट्वा इदानीं परिष्कृतं रूपं किमस्ति अष्टाध्यायी मध्ये अष्टाध्यायीपुस्तकेषु इति चेत् सूत्रद्वयं दत्तं वर्तते। किन्तु यत्र कुत्रापि वयं योगविभागं कुर्मः तत्र तु तथा नास्ति किल? कुत्र कुत्र अत्यल्पं वर्तते एवं। योगविभागकरणं सर्वत्र न दृश्यते। भूरिदर्शनं तस्य योगविभागस्य न भवति। यत्र यत्र भवति उदाहरणार्थं जाग्रो विचिन्नलिङ्गित्सु इति एकं सूत्रं वर्तते। श्रुतं स्यात्। जाग्रो विचिन्नलिङ्गित्सु इति एकं सूत्रं दृष्टं तत् कुत्र पुगन्तलघूपधस्य च इत्यस्मिन् प्रकरणे सार्वधातुकारधातुकयोः इत्यस्मिन् प्रकरणे सप्तमाध्यायस्य तृतीये पादे वा? सत्यं तृतीये पादे सार्वधातुकारधातुकयोः जाग्रो विचिन्नलिङ्गित्सु पुगन्तलघूपधस्य च इति अयं सूत्रक्रमः वर्तते। तत्र जाग्रो विचिन्नलिङ्गित्सु इति एकं सूत्रं सूत्रकारस्य। तत्र दोषान् दृष्ट्वा भाष्यकारः किं करोति? जाग्रः इति एको योगः स्यात्, अविचिन्नलिङ्गित्सु इति अपरं सूत्रं स्यात् इति योगविभागं शास्ति। तथैव परिहारं कर्तुं शक्यते, योगविभागः नापेक्षते इति कृत्वा स एव सिद्धान्ति, तत्रैव भाष्यकारः सिद्धान्तपक्षं स्थापयित्वा मास्तु तत्र योगविभागः इति अन्ते निर्णयं करोति। तेन परिष्कृतं रूपं किमस्ति सूत्रस्य इति चेत् एकमेव सूत्रं, सूत्रद्वयं नास्ति। यत्र योगविभागः स्थितः भवति, सिद्धान्तरूपेण स्थितो भवति भाष्ये, तं स्थितपक्षम् अङ्गीकृत्य इदानीं यानि पुस्तकानि मुद्रितानि भवन्ति अष्टाध्यायी, तत्र योगविभागरूपमेव तत्र दर्शनं, विभक्तमेव दृश्यते सूत्रम्, अविभक्तं सूत्रं न दृश्यते। रामलाल कपूर ट्रस्ट इति तत्र प्रकाशकः वर्तते, रामलाल कपूर ट्रस्ट इति, तत्र मुद्रिते पुस्तके तावत् उय उङ् इति तदेव रूपम्, एकमेव सूत्रं वर्तते। कुतः इति चेत् ते एवं मन्यन्ते, अष्टाध्यायी इत्युक्ते कस्य? अष्टाध्यायी तावत् पाणिनेः। पाणिनिः यथा रचितवान् तथैव सूत्रम् अस्माभिः कण्ठस्थीकरणीयं, सूत्राणां कण्ठस्थीकरणं तथैव करणीयमिति कृत्वा उय उङ् इति एकं सूत्रमेव तत्र मुद्रितं वर्तते। अन्येषु पुस्तकेषु तथा नास्ति। अन्येषु पुस्तकेषु सिद्धान्तमाश्रित्य, सिद्धान्तकौमुदी वा अथवा महाभाष्यस्य सिद्धान्तान् समालोच्य तत्र किं कृतं तैः इति चेत् योगविभागं कृतं। यत्र यत्र योगविभागः स्थितः वर्तते, योगविभागः करणीय एव इति भाष्यकारः यदि वदति तर्हि तम् अङ्गीकृत्य सूत्रे योगविभागं कृत्वा एव पठन्ति, केचन तथा न पठन्ति। एवम्। अवगतं वा? आं महोदय। एवं च उयः इति एकं सूत्रम्, ऊङ् इति अपरं सूत्रं। सूत्रकारस्य तावत् तथा न अभिप्रायः। सूत्रकारस्तावत् उय उङ् इति एकं सूत्रं शास्ति, भाष्यकारस्य वृत्तिकारस्य च एवमेव अभिप्रायः वर्तते, उय उङ् इति। उयः इति एकं सूत्रम्, ऊङ् इति अपरं सूत्रम् इति। इदानीम् ईदूतौ च सप्तम्यर्थे, ईदूतौ च सप्तम्यर्थे इदं सूत्रं कुत्र अस्ति इति चेत् प्रगृह्यसंज्ञाप्रकरणस्य अन्ते वर्तते। अष्टाध्यायी अस्ति चेत् इदं सूत्राणाम् अयं क्रमः वर्तते खलु। ईदूदे द्विवचनं प्रगृह्यम् इत्यारभ्य उय उङ् ईदूतौ च सप्तम्यर्थे इति एतत् सूत्रपर्यन्तं पश्यन्तु। तत्र मध्ये चकारः न विद्यते, अत्र चकारः विद्यते, ईदूतौ च इति।
ईदूदे द्विवचनं प्रगृह्यम् अधसोमात् शे निपात एका जनाङ् ओत् सम्बुद्धौ शाकल्यस्येतावनार्षे उयः ऊङ् ईदूतौ च सप्तम्यर्थे इति चकारः अत्र विद्यते वा चकारः चकारः किमर्थमत्र प्रयुक्तः इति चेत् समुच्चयनं समुच्चायकः अयं चकारः एतत् प्रकरणस्य समुच्चायकरूपः तिष्ठति अयं चकारः एतेन ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रम् आरभ्य इति सूत्रात् एतत् सूत्रपर्यन्तम् ईदूतौ च सप्तम्यर्थे इति एतत् सूत्रपर्यन्तम् एकं प्रकरणं प्रगृह्यसंज्ञाप्रकरणम् इति एतद् द्योतनार्थम् अत्र चकारः विद्यते समुच्चायकः चकारः संस्कृतभाषायां कुत्र उपयुज्यते प्रायेण अन्ते खलु रामः लक्ष्मणश्च गच्छतः इति चकारः वाक्ये तावत् अन्ते प्रयुज्यते एवम् अत्रापि यदि एतद् एकं वाक्यं भवति प्रगृह्यसंज्ञाप्रकरणं यदि एकं वाक्यं भवति ईदूदे द्विवचनं प्रगृह्यम् इत्यारभ्य ईदूतौ च सप्तम्यर्थे इति एतत् सूत्रपर्यन्तम् यदि एकवाक्यम् एकं प्रकरणम् इति पश्यामः तदा चकारः सर्वान्ते विद्यते अवगतं वा समुच्चय इत्युक्ते समुच्चयः इत्युक्ते कलेक्टिव् टु कलेक्ट् टु पुट् टुगेदर् एवं एकत्र स्थापनं समुच्चयः एवं च एतद् भिन्नं भिन्नं वाक्यं न इति एतद् वक्तुं मम अभिप्रायः ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रादारभ्य इति सूत्रम् आरभ्य अत्र एतत् सूत्रपर्यन्तम् ईदूतौ च सप्तम्यर्थे इति एतत् सूत्रपर्यन्तं तत् प्रगृह्यसंज्ञाप्रकरणम् इति अनुवर्तते नाम अष्टाध्यायीं दृष्ट्वा तो हि कौमुदी ग्रन्थेषु तत्सर्वं व्यवस्थितं भवति प्रगृह्यसंज्ञाप्रकरणं गुणसंज्ञाप्रकरणम् इत्संज्ञाप्रकरणम् इति कृत्वा प्रकरणम् इति तत्र शीर्षिका भवति परन्तु अष्टाध्यायी सूत्रं दृष्ट्वा अष्टाध्यायी पुस्तकं दृष्ट्वा तत्र सूत्राणां दर्शनेन एतत् प्रकरणं कियत्पर्यन्तं गच्छति इति परिशीलनीयं चेत् तत्र चकारं पश्यन्तु एकं सूत्रम् आरब्धं कियत्पर्यन्तम् इदं गच्छति इति चेत् अत्र चकारं सूचयति चकारः सूचको भवति प्रकरणस्य सूचको भवति चकारः ईदूदे द्विवचनं प्रगृह्यम् इत्यारभ्य एतत् सूत्रपर्यन्तं मध्ये कुत्रापि चकारस्य दर्शनं नास्ति दृष्टं वा ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रादारभ्य ईदूतौ च सप्तम्यर्थे इति एतत् सूत्रपर्यन्तं मध्ये कुत्रापि चकारस्य सन्निवेशः नास्ति अत्र समुच्चयं करोति ईदूतौ च इति अस्य सूत्रस्य अनन्तरं किं सूत्रम् ईदूतौ च सप्तम्यर्थे दाधाघ्वदा घुसंज्ञा आरभ्यते प्रकरणान्तरं जातम् एतावत् पर्यन्तं प्रगृह्यसंज्ञाप्रकरणम् इति एतद् द्योतनार्थं किं करोति सूत्रकारः क्वचित् चकारं योजयति तेन एतत् समुचितं भवति ईदूदे द्विवचनं प्रगृह्यम् इत्यारभ्य ईदूतौ च सप्तम्यर्थे इति एतत् सूत्रपर्यन्तं सर्वं प्रगृह्यसंज्ञाप्रकरणम् अवगतं वा भवतु पदविभागः कः भवति ईदूतौ प्रथमाविभक्तेः द्विवचनं सप्तम्यर्थे इति विषयसप्तमी सप्तम्यर्थे किं भवति यदा ईदूतौ भवतः तदा प्रगृह्यसंज्ञा भवति शब्दरूपमिति अध्याहारः भवति ईदूतौ ईकार ऊकारौ सप्तम्यर्थे विद्यमानौ इति एवं न ईदूतौ इति तद्विशेषणं तेन तदन्तविधिः सप्तम्यर्थे वर्तमानम् ईदन्तं शब्दरूपम् ऊदन्तं शब्दरूपं च इति ईदूतौ इति सूत्रे ईदूतौ इति पदं वर्तते शब्दरूपम् इति पदस्य अध्याहारः करणीयः ईदूतौ
ईत् ऊत् शब्दरूपम्, ईत् शब्दरूपम् ऊत् शब्दरूपम् इति भवति। ईत् ऊतौ इति शब्दरूपम् इत्यस्य विशेषणम्। ईत् इति शब्दरूपम् इत्यस्य विशेषणं किं भवति अर्थः? ईदन्तं शब्दरूपम् इति। ऊत् इति शब्दरूपस्य विशेषणम्, ऊदन्तं शब्दरूपम्, येन विधिः तदन्तस्य इति। विशेषणं तदन्तस्य संज्ञा स्यात् इति उक्तं खलु, तेन ईदन्तं शब्दरूपम् ऊदन्तं शब्दरूपम् इति फलितार्थः। अवगतं वा? आं महोदय। शब्दरूपमिति मध्ये अध्याहारः करणीयः, शब्दरूपमिति पदस्य अध्याहारः मध्ये करणीयः। ईदूतौ च सप्तम्यर्थे इत्यत्र शब्दरूपम् इत्यस्य अध्याहारः करणीयः। तदुक्तमत्र। शाकल्यस्य इतावनार्षे इति निवृत्तं। शाकल्यस्य इतौ अनार्षे इति सम्पूर्णं निवृत्तं। किमनुवर्तते? प्रगृह्यमिति एतावदेव। ईदन्तम् ऊदन्तं च शब्दरूपं सप्तम्यर्थे वर्तमानं प्रगृह्यसंज्ञं भवति इति। अवगतं वा? ईदन्तम् ऊदन्तं च शब्दरूपं, शब्दरूपम् इत्यस्य अध्याहारात् ईत् ऊत् इति तस्य विशेषणात् तदन्तविधिर्भवति। ईदन्तं शब्दरूपम् ऊदन्तं शब्दरूपम् इति। सप्तम्यर्थे इति पदं तु सूत्रे एव वर्तते। सप्तम्यर्थे वर्तमानं प्रगृह्यसंज्ञं भवति। अवगतं वा? उदाहरणं किम्? अध्यास्यां मामकी तनु इति अथर्ववेदस्य पैप्पलादसंहितायां किं वर्तते? अध्यास्यां मामकी तनु इति वाक्यं वर्तते अथर्ववेदे। अध्यास्यां मामकी तनु इत्यत्र मामकी तनु इति एतद् उदाहरणं। मामकी इति ईकारान्तं, तनु इति ऊकारान्तं पदं यद् विद्यते तत् सप्तम्यर्थे विद्यमानं वर्तते। सप्तम्यर्थे वर्तते। मामक्याम् इत्यस्मिन् अर्थे मामकी, तन्वाम् इत्यस्मिन् अर्थे तनु इति। अध्यास्यां मामकी तनु वास्तवं किं स्यात्? कथं स्यात्? अत्र अध्यास्यां मामक्यां तन्वाम् इत्यासीत् इति वक्तव्ये अध्यास्यां मामकी तनु इति पठति वेदे। तस्य अनुकरणं करोति कश्चित् पदकारः। किं कुर्वन्ति? मामकी इत्यस्य अनुकरणं कुर्वन्ति। मामकी इति तनु इति एवं। यदा मामक्याम् इत्यस्मिन् अर्थे प्रयुक्तस्य मामकी इत्यस्य अनुकरणं कुर्वन्ति, इति शब्दं च तत्र संयोजयन्ति, तदा अस्य उदाहरणं भवति। अस्य सूत्रस्य उदाहरणं तदा भवति। वेदे यथा पठितं वर्तते तत्र तु अस्य न किञ्चित् प्रयोजनं, परन्तु मामकी तनु इति एतयोः शब्दयोः यदा अनुकरणं कृत्वा तत्र इति शब्दस्य प्रयोगं च यदि कुर्वन्ति जनाः, तदा अस्य सूत्रस्य उदाहरणं भवति। मामकी प्लस् इति यदा भवति तदा अस्य उदाहरणं भवति। अस्य सूत्रस्य सञ्चारः तदा भवति। मामक्याम् इत्यस्मिन् अर्थे इदानीं मामकी एतत् पदं यदा इति शब्दात् पूर्वं भवति तदा किं भवति? ईदूतौ च सप्तम्यर्थे वर्तते। लौकिके अपि भवति वा महोदय? न श्रुतं। भाषायामपि भवति वा? भाषायां न। एतत्तु पदकाराः यदा प्रयोगं कुर्वन्ति एव। भाषायाम् एवं कुत्रापि नास्ति। सप्तम्यर्थे विद्यमानम् ईकारान्तं पदं कुत्रापि नास्ति लोके। सप्तमी विभक्तिः स्यात्, तद् ईकारान्तः स्यात्। कुत्रापि अस्ति वा? गौरी इति पदं वर्तते। अस्य गौर्याम् इत्येव। गौर्याम् इति भवति। आकारान्तं पदं वर्तते। ऊकारान्तस्य इति भवति। सत्यं। एवं सर्वत्र ऊकारान्तम् ईकारान्तं च सप्तम्यर्थे वर्तमानं पदं
लोके नास्ति, ओ हाँ, वेदे एव स्यात्, तस्य उपलब्धिः तावत् वेदे स्यात्, अतः वेदवाक्यमेव उदाहरणाय दर्शयति। हम्म? अध्यास्यां मामकी तनु इत्यत्र अयम् ईकारः वर्तते, सप्तम्यर्थे विद्यमानः वर्तते। सप्तमी आसीत् परं सा लुप्ता, तस्य अर्थः विद्यते। महोदय, हा, एका शङ्का अस्ति। ईत् ऊत् इति तपरकरणं कृतमस्ति अत्र। हा, अत्र ह्रस्व इकारः अन्तर्भवति वा ईत् न न इत्यत्र? न न, अत्र असन्देहार्थं तपरकरणम्। ईकार उकारोर् इति तकारः असन्निविष्टः स्यात् तर्हि सन्धि जाता स्यात्। आम् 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 आम्। सन्देहार्थं तपरकरणं, मध्ये तपरकरणम् एतदर्थमेव, सन्देहः न स्यात्, नो चेत् तत्र यणादेशः स्यात्। तत्रापि स्पष्टार्थमेव। एवं च ह्रस्वस्य इकारस्य ह्रस्वस्य उकारस्य च ग्रहणं नास्ति, दीर्घयोरेव ईकार उकारयोर्ग्रहणं। दीर्घ उकारः दीर्घः ईकारः सप्तम्यर्थे विद्यमानः कुत्रापि नास्ति लोके, अतः वेदे एवं दृष्ट्वा तस्यैव उदाहरणं दर्शयति। परन्तु वेदे प्रगृह्यसंज्ञा उपयोगी कुत्रापि नास्ति ईकारः। अयम् ईकारः प्रगृह्यसंज्ञः भवति कुत्र, मामकी इत्यत्र। परन्तु प्रगृह्यसंज्ञायाः प्रयोजनम् अस्ति वा तत्र, मामकी तनु इत्यत्र? प्रयोजनं नास्ति। प्रगृह्यसंज्ञायाः प्रयोजनं कदा भवति? प्लुतः प्रगृह्य अचिनित्यम् इति उच्यते। अचितो शब्दे परे एवं भवति प्रगृह्यसंज्ञायाः प्रयोजनम्। अस्मिन् वाक्ये अजादि शब्दः नास्ति एव, मामकी तनु इत्यत्र। तर्हि अस्य किं प्रयोजनम् इति चेत् अत्र प्रयोजनं नास्ति, वेदे प्रयोजनं, साक्षात् वाक्ये प्रयोजनं नास्ति, तत्तु स्वरूपदर्शनार्थं निदर्शितं। तत्र तस्य वाक्यस्य प्रदर्शनं किमर्थं कृतं? स्वरूपदर्शनम्। अत्र अस्ति एवं सप्तम्यर्थे विद्यमानम् एकम् ईकारान्तं पदं विद्यते, एवमेव ऊकारान्तं सप्तम्यर्थे विद्यमानं पदमेकं अत्र अस्ति इति कृत्वा तस्य अनुकरणं यदा भवति, यदा पदकाराः यदा एतं पदम् अनुकुर्वन्ति तदा इति शब्दं ते योजयन्ति, तदा अस्य उदाहरणं भवति। अत्र मामक्याम् इति सप्तम्यर्थे मामकी इति प्रयोगं कृतं वा, अथवा मामकी इति सप्तम्यर्थं पदमेव वा? न न न, मामकी इति पदं, मामकी इति ईकारान्तं पदं। मामकी इति ईकारान्तं पदं, तस्य अनन्तरं सप्तमी विभक्तिः आगता आसीत्, परं सा लुप्ता, सा नास्ति इदानीं सप्तमी। नी इति सप्तमी विभक्तिः आगत्य निवृत्ता, तस्य लुप् जाता, सुपां सुलुक् इति सूत्रेण। इदानीं सप्तम्याः श्रवणं नास्ति, परन्तु सप्तम्याः अर्थः विद्यते। लुप्तसप्तमीकं पदम्। लुप्तसप्तमीकं पदम्। अत्र लुप्तसप्तमीकं पदम् इत्यस्य को अर्थः? अर्थोऽपि लुप्तः इति वा इति चेत् न, अर्थस्तु विद्यते, परं विभक्ति तस्य विभक्तेः श्रवणं न भवति। तस्य यदा अनुकरणम् इति शब्देन कुर्वन्ति, इति शब्देन सह कुर्वन्ति, तदा अस्य सूत्रस्य प्रसक्तिर्भवति। ईदूतौ च सप्तम्यर्थे इति। इदं कार्योदाहरणं। मामकी इति, तनु इति इति। अवगतं वा? इदानीम् एकम् अन्यत् उदाहरणं दर्शयति, यत्र वेदे एव साक्षात् अस्य सूत्रस्य प्रसक्तिर्भवति। कार्योदाहरणं दर्शयति। सोमो गौरी अधिश्रितः इति। सोमो गौरी अधिश्रितः इति एकं ऋग्वेदस्य उदाहरणम्। अत्र गौरी अधिश्रितः, गौर्याम् अधिश्रितः इति प्रसक्ते गौरी अधिश्रितः इति पाठः। गौर्याम् इति प्राप्ते गौरी इति निर्देशः वर्तते वेदे। अधिश्रितः इति अकारादिः अजादिः शब्दः परे विद्यते। प्लुतप्रगृह्या च नित्यमिति तु साक्षात् प्राप्नोति अत्र। अवगतं वा? गौरी शब्द का सप्तमी विभक्ति कौन सा सूत्र से लोप हो गया? यहाँ पर सुपाम सुलुक पूर्व सवर्णाच्छेया डाड्याया जालः इति सूत्रं वर्तते।
सुपां स्थाने सुलुक् हाँ, भवति, सुपां स्थाने हाँ, सुलुक् हाँ, भवति। सुलुक् स्वां स्थाने सु लुक् पूरसवर्णः शे याट् इयाच् आल इति एवम् आदेशाः भवन्ति। हाँ, हाँ, सुपां सु, सुपां स्थाने सु इति आदेशः भवति। तृतीया विभक्तेः स्थाने प्रथमा विभक्तेः दर्शनं भवति लोके, क्षम्यतां वेदे। क्वचित् वेदे कथं भवति इति तृतीयार्थे प्रथमा विभक्तिः, चतुर्थ्यर्थे प्रथमा विभक्तिः, द्वितीयार्थे च प्रथमा विभक्तिः, एतत् बहुत्र दृश्यते। अच्छा, एतत् कथं भवति इति चेत् सुपां स्थाने सु इति आदेशः भवति। हाँ, हाँ, एवं लुक् भवति क्वचित्, सुपां स्थाने लुक् भवति। यस्याः विभक्तेः तत्र श्रवणम् आसीत् तस्य विभक्तेः लुक् जायते, तस्याः विभक्तेः लुक् जायते, लुप्यते सा विभक्तिः क्वचित्। सुपां सु लुक् शे, शे इत्येषः पूर्वं श्रुतं शे इत्यस्मिन् सूत्रे अस्मे इन्द्रा बृहस्पति इति। सुपां सुलुक् पूर्वसवर्णाच्छेया डाड्या जालः इति सूत्रात् यदा लुक् जायते, सप्तम्याः लुक् भवति, तदा अस्य उदाहरणं। सोमो गौरी अधिश्रितः इत्यत्र गौरी प्लस् ङी इति आसीत्, तस्याः ङेः लुक् भवति, गौरी इति इदानीं लुप्तसप्तमेकं पदं, सप्तम्याः अर्थः विद्यते, सप्तमे तु न श्रूयते। अधिश्रितः इति अजादिः, अजादिपदं विद्यते, तस्मिन् परतः गौरी इत्यस्य ईकारान्तस्य ईकारान्तं शब्दरूपं सप्तम्यर्थे विद्यमानं प्रगृह्यसंज्ञं भवति इति गौरी इत्यस्य प्रगृह्यसंज्ञा भवति। प्रगृह्यसंज्ञायां च सत्यां प्रकृतिभावः सोमो गौरी अधिश्रितः, गौर्यधिश्रितः इति न भवति, गौरी अधिश्रितः इत्येव भवति। अवगतं वा? तदेव मम इयं तनु इति मामकी तनु, तस्येदम् इत्यस्मिन् अर्थे तवक ममकावेकवचने इति सूत्रं वर्तते। तेन मम अस्मशब्दस्य ममक इति आदेशो भवति, तवक ममकौ एकवचने खञ् प्रत्ययः भवति अथवा ऐ ऐ अण् किमपि भवति प्रत्ययः तद्धितः। तेन मामकम् अथवा मामकी तनु इति ऊकारान्तः स्त्रीलिङ्गः, अयं शब्दस्तावत् ऊकारान्त स्त्रीलिङ्गशब्दः तनु इति। मामकी तनु अतः स्त्रीलिङ्गपदस्य विशेषणं मामक इति, मामकी इति स्त्रीलिङ्गे मामकी इति ङी प्राप्नोति। मम इयं तनु इति अर्थे मामकी तनु, तस्यां मामक्यां तन्वाम् इति स्यात् इति प्राप्नोति स्म, परन्तु मामकी प्लस् ङी तनु प्लस् ङी इति स्थिते सुपां सुलुक् इति ङेः लुक् भवति। किम् अवशिष्टं? मामकी अन्यत् तनु इति। अर्थे प्रयुक्तस्य शब्दस्य स्वरूपे, शब्दस्वरूपे व्यवस्थापनाय यदा इति शब्दः प्रयुज्यते तदा अस्य उदाहरणम्। मामकी इति वेदे यस्मिन् अर्थे वर्तते तस्य स्वरूपे संस्थापनार्थं यदा इति शब्दः प्रयुज्यते, इत्युक्ते अनुकरणं यदा क्रियते, इति शब्देन सह यदा अनुकरणं कुर्वन्ति जनाः, तदा अस्य सूत्रस्य उदाहरणं भवति। अवगतं वा? वेदवाक्ये तावत् उदाहरणं न भवति अस्य, परन्तु तस्य यदा अनुकरणं शब्दस्वरूपे रूपे स्थितस्य शब्दस्य शब्दस्वरूपे यदा व्यवस्थापनाय इति शब्दः प्रयुज्यते, इति शब्दः किं करोति? यः शब्दः यस्मिन् अर्थे विद्यते तस्मादर्थात् व्यवच्छेद्य अपसर्त्य किं करोति? शब्दस्वरूपे तं व्यवस्थापयति।
कोऽर्थः अस्य? यदा यदा इति शब्दः प्रयुज्यते, इति यदा वदामः, उदाहरणार्थं देवदत्तः यज्ञदत्तं किमपि आह किमपि वदति। स यज्ञदत्तः देवदत्तस्य वचनं श्रुत्वा अन्यं वदति, देवदत्तः माम् एवम् इति आह इति। किं भवति? इति शब्दः अर्थे प्रयुक्तं शब्दं स्वरूपे व्यवस्थापयति। इतोपि सम्यक् उदाहरणं परिशीलयामः। अग्नेर्ढक् इति सूत्रं वर्तते। अग्नेर्ढक् इति, अग्नि इति प्रातिपदिकात् ढक् प्रत्ययो भवति। अग्नि इति प्रातिपदिकात् ढक् इति प्रत्ययो भवति। अग्नि इति शब्दस्य को अर्थः? अग्निशब्दस्य को अर्थः अत्र? अग्निशब्द एव अर्थः। कथं? अग्निशब्दस्य ज्वलनः, प्रकाशकः, दहनवान् एवं सर्वम् अर्थः वर्तते खलु, दहनः इति सर्वं। सः अर्थः, प्रकाशरूपः अर्थः नास्ति तस्य खलु। लोके अग्निमानय इत्युक्ते कस्य आनयनं भवति? शब्दस्य आनयनं भवति वा अथवा अग्निपदार्थस्य आनयनं भवति वा? अग्नेः आनयनम्, अग्निपदार्थस्य आनयनं लौकिक अर्थस्य आनयनं शक्यते। स्वं रूपं शब्दस्य शब्दसंज्ञा इति महिम्ना स्वं रूपं शब्दस्य संज्ञा भवति। अस्मिन् शास्त्रे शब्दस्य यो अर्थः विद्यते स अर्थः अत्र न ग्राह्यः, अपि तु तस्य शब्दस्वरूपः एव अर्थः अत्र इति वदति। लोके कथं साधयन्ति इमम् अर्थं कथं साधयन्ति लोके? यदि शब्दस्य उच्चारणेन यदि शब्दस्य स्वरूप एव ग्राह्यः, अर्थः न इति यदा विवक्षा भवति, जनाः किं कुर्वन्ति? इति शब्दं योजयन्ति। स्वं रूपं शब्दस्य शब्दसंज्ञा इति सूत्रस्य यत् फलं भवति, तत् फलं यदि शास्त्रात् बहिः लौकिके व्यवहारे तत्फलं यदि अपेक्षितं भवति, तर्हि जनाः किं कुर्वन्ति? इति शब्दं योजयन्ति। अग्नि इति इदानीं को अर्थः? शब्द एव अर्थः खलु। अग्निं पश्य अथवा अग्निमानय इत्युक्तं। सः अन्यत् किमपि आनयति। सः किं वदति? अरे मया किम् उक्तम्? अग्निम् इति उक्तं, न तु जलम् इति वदति सः। अग्निम् इत्युक्तम्। अग्निम् इत्यस्य को अर्थः इदानीम्? अग्निशब्दः लौकिके अर्थः। लौकिकः स एव अर्थः खलु। आम् सत्यं। शब्दस्वरूपे स्थापनार्थं जनाः किं कुर्वन्ति इति चेत् इति शब्दं योजयन्ति। किं करोति इति शब्दः इति चेत् अर्थे प्रयुक्तं शब्दं स्वरूपे व्यवस्थापयति। यस्य शब्दस्य यः अर्थः आसीत् तम् अर्थं व्यवच्छिद्य केवलं शब्दस्वरूपः, शब्दस्य अर्थद्वयं वर्तते। एकस्तु स्वरूपः एव अर्थः तस्य, अन्यः तावत् पदार्थरूपः। एवं अर्थद्वयं शब्दस्य विद्यते। इति शब्दमहिम्ना किम्? इति शब्दस्य प्रयोगः किं करोति इति चेत् शब्दस्य पदार्थरूपः यः अर्थः विद्यते तम् अपाकरोति। शब्दस्य स्वरूपः एव वर्णात्मकः तमेव अर्थम् उद्भावयति। अवगतं वा? एवं च अर्थे प्रयुक्तस्य शब्दस्य स्वरूपे व्यवस्थापनाय यदा इति शब्दः प्रयुज्यते तदा अस्य उदाहरणं भवति। मामकीतनु अध्यास्यां मामकीतनु इत्यत्र इदम् उदाहरणं न। तस्य यदा इति शब्देन सह यदा अनुकरणं वा क्रियते तदा
अस्य उदाहरणम् मामकी इति तनु इति इत्येवं यदा प्रयोगः भवति तदा अस्य सूत्रस्य उदाहरणं भवति। एक बार हिंदी में समझाएंगे प्लीज। जी जी जी। लोक में जब हम इति शब्द का प्रयोग करते हैं तो वो क्या होता है, शब्द के दो अर्थ होते हैं, एक पदार्थ रूप अर्थ है, एक उसका स्वरूप। अग्नि ऐसे कहेंगे तो उसका जो अग्नि रूप, अग्नि का जो पदार्थ रूप अर्थ है, जो प्रकाश और दहन करने वाला, प्रकाश और दहन सारे जो अर्थ हैं उसके, तो वो भी एक अर्थ है उसका अग्नि शब्द का। एक उसका अपना स्वरूप, अकार गकार नकार इकार, गकार नकार, हाँ, ये उसका जो स्वरूप है। ये दो अर्थ हैं एक शब्द का, बराबर। हाँ, तो हम जब उसका स्वरूप ही अर्थ लेना चाहेंगे, हाँ, उसका जो दहन आदि जो गुण है उसके, उसको ना लेकर केवल उसका जो अकार गकार जो रूप है उसका, केवल उसको ही संबोधित करना चाहे तो लोग क्या करते हैं, उस अग्नि शब्द के साथ इति शब्द का प्रयोग कर देते। ओके ओके ओके। अग्नि इति ऐसे कहने से वो अपना जो पदार्थ वाला अर्थ है उसको छोड़ देता है, और वो जो स्वरूप वाला जो अर्थ है उसका अकार गकार वाला, उसको उद्भावित करता है। ये इति शब्द का महिमा है, इति शब्द की ये महिमा है। सूत्रकार ने ये देखा कि इस शास्त्र में सिर्फ इसी का ही उपयोग होता है, जो स्वरूप जो अर्थ है शब्द का, इसी का ही उपयोग होता है शास्त्र में, व्याकरण शास्त्र में। तो सूत्रकार ने ये देखा कि हर सूत्र में मैं हर शब्द के बाद में इति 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 कह नहीं सकूंगा, बहुत लंबा हो जाएगा सूत्र शास्त्र। तो इस कारण सूत्रकार ने एक उपाय सोचा है कि मैं इस शास्त्र में जब भी शब्द का प्रयोग करूंगा उसका ध्वन्यात्मक अर्थ ही लेना है। स्वम रूपम शब्दस्य शब्द संज्ञा इति। स्वम रूपम, हाँ, शब्दस्य स्वम रूपम एव, हाँ, संज्ञा, हाँ, शब्दशास्त्रे या संज्ञा ताम विना। अच्छा, स्वम रूपम मतलब शब्द का जो स्वरूप अपना रूप है, रूप जो अपना अकार गकार वाला जो ध्वन्यात्मक रूप है उसी को ही ग्रहण करना है। अग्निर्ढक ये कहेंगे तो अग्नि पदार्थ का जो ज्वलन द्योतन इत्यादि जो अर्थ है वो अर्थ स्वीकार नहीं करना है, क्योंकि उसके साथ ढक प्रत्यय का योग हो नहीं सकता, जल जाएगा। नहीं, कुछ प्रयोग नहीं है। ढक ये जो शब्द जो उच्चारण करते हैं या जो प्रत्यय का उपयोग होता है वो अग्नि पदार्थ के साथ उसका कोई संबंध नहीं हो सकता, संबंध ही नहीं है। हाँ। तो अगर किसी से संबंध हो सकता है तो वो उसका स्वरूप के साथ हो सकता है। अकार गकार वाला जो स्वरूप है उसका, उसके साथ ढक ये शब्द का संबंध हो सकता है। तो इस कारण सूत्रकार ने ये सोचा कि हर जगह क्या करना चाहिए था सूत्रकार को, अग्ने रीति ढक इति, अग्ने रीति ढक, मातृपितृभ्याम इति श्वसा। हर जगह जहां भी प्रत्यय का विधान या सिर्फ शब्द का स्वरूप का अर्थ सूत्रकार का अभिप्राय हो तो वह हर जगह क्या करना चाहिए था, उसको सूत्रकार को इति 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 शब्द करते रहना चाहिए था। तो सूत्रकार ने एक उपाय सोचा कि हम इति इति शब्द के बार बार उपयोग करने से अच्छा है एक सूत्र उसके लिए रचना कर देते हैं कि हमारे शास्त्र में, इस व्याकरण शास्त्र में शब्द को आप शब्द का जो स्वरूप है उसी अर्थ में लेना है। शब्द का जो पदार्थ रूप अर्थ है उसको यहाँ पर लेना ही नहीं है। परंतु जो इस शास्त्र में कहे गए संज्ञा शब्द है, जैसे वृद्धि, गुण, प्रगृह्यम इत्यादि, तो वहां क्या क्या लेना है, क्या उसका भी शब्द का स्वरूप ही लेना है? तो कहा कि शब्द शास्त्र या संज्ञा ताम विना, उसको छोड़ दीजिए। वहां तो जैसे लोक में शब्द कहने से उसका जो अर्थ लेते हैं वही लेना है। वृद्धि कहेंगे तो वृद्धि वकार रकार धकार धकार इकार ऐसा लेना नहीं है। फिर क्या लेना है वहां पर? आदैच यही लेना है, क्योंकि हमने इस वृद्धि शब्द का ये अर्थ है ये बताया हमने वृद्धि आदैच सूत्र। हाँ, नहीं तो यहाँ भी क्या होता, सोम रूपम शब्द से शब्द संज्ञा, वही अनर्थ हो जाता है। शब्द का स्वरूप ही लेना है। वृद्धि कहेंगे तो वृद्धि ही होगी, वकार रकार वाला जो स्वरूप है उसका वही आने लगेंगे, जो कि इष्ट नहीं है। सो इस शास्त्र में जो संज्ञाकरण करते हैं
तो उसका तो अर्थ होगा, अर्थ पदार्थ अर्थ होगा। परंतु जहां जहां साक्षात शब्द का स्वरूप निर्देश करते हैं, शब्द का ही उच्चारण कर देते हैं, निर्देश कर देते हैं, वहां उसका शब्द का जो अपना जो स्वरूप है वर्णात्मक, उसका लेना है ग्रहण। तो ये इति शब्द के होते हुए जो लाभ हो रहा था उसको सूत्रकार ने एक सूत्र करके लाभान्वित कर दिया इसका। तो इति शब्द का ये महिमा थी कि इति शब्द को जहां भी हम प्रयोग करेंगे वहां यही सही होगा। जहां भी शब्द अपना पदार्थ को कह रहा था वो अपना पदार्थ को छोड़कर अपने शब्द स्वरूप में, यानी जो वर्णात्मक जो ध्वन्यात्मक जो शब्द स्वरूप है उसका, उसमें व्यवस्थित हो जाता है। वही उपयोग यहाँ भी कर रहे हैं हम लोग। मामकी तनु, इस वाक्य में जो शब्द हैं, जो दो शब्द हैं मामकी तनु, उसको हमने इति शब्द के साथ अनुकरण कर दिया। तो ये इति शब्द के साथ साथ क्या होगा, ये अपना स्वरूप में व्यवस्थित हो जाएगा। मकार, आकार, मकार, अकार, ककार, ईकार, ये जो शब्द का जो स्वरूप वाला है इस अर्थ में व्यवस्थित हो जाता है। इसके साथ साथ इसका मतलब ये नहीं कि इसका अर्थ पूरा ही छूट गया। इति शब्द जो है उसको पूरा ही अर्थ को हटा देता है, सिर्फ ध्वन्यात्मक अर्थ ही रखता है। तो ये भी नहीं है कि इति शब्द का यदा यदा प्रयोगः इति शब्दस्य भवति तदा अर्थस्य अपसरणं संपूर्णतया न भवति, क्वचित् अर्थस्यापि तत्र संसृष्टिः भवति, संसर्गः अर्थस्यापि भवति। अतः सप्तम्यर्थः इदानीं विद्यते अत्र। सप्तमी का अर्थ यहाँ है परंतु वो सप्तमी नहीं है, लुक के द्वारा लुप्त हो चुका है। सप्तम्यर्थे विद्यमानम् इदं मामकीति ईकारान्तं पदम्। तस्य यदा इति शब्दस्य पूर्वं प्रयोगः भवति, इति शब्दात् पूर्वं प्रयोगः भवति, तदा अस्य सूत्रस्य उदाहरणं भवति। अवगतं वा? आं महोदय। अस्तु, इदानीं प्रत्युदाहरणं पश्यामः। इदं तु तावत् उदाहरणानि। किं किं? मामकी इति, तनु इति, सोमो गौरी अधिश्रितः इति, एतत् त्रितयम् अस्य सूत्रस्य उदाहरणम्। अवगतं वा? इदानीं प्रत्युदाहरणं पश्यामः। यदि सूत्रे ईदूतौ इति किं, यदि ईदूतौ नस्ति, केवलं सप्तम्यर्थे इत्यस्ति, सप्तम्यर्थे विद्यमानं यत् पदं शब्दरूपं किं भवति? प्रगृह्यसंज्ञं भवति इत्यर्थः भवति। ईदूतौ नास्ति, ईदूतौ इति किं? यदि यस्मिन् सूत्रे ईदूतौ इति न स्यात् तर्हि सूत्रं किं स्यात्? सप्तम्यर्थे इति स्यात्। सप्तम्यर्थे च इति स्यात्। सप्तम्यर्थे च किं भवति? प्रगृह्यसंज्ञा भवति इति। तेन किं भवति? प्रियः सूर्ये प्रियो अग्ना भवति इति ऋग्वेदे इदम् उदाहरणम्। सप्तम्यर्थे अत्र अग्ना इति, अग्ना इति आकारादेशः क्रियते, डा इति आदेशः भवति। अग्निशब्दात् परस्य सप्तम्याः डा इत्यादेशः भवति। सुपां सुलुक् पूर्वसवर्ण शे शेय तत्र डा देशः तस्मिन्नेव सूत्रे वर्तते। निमिषम्, सुपां सुलुक् पूर्वसवर्णात् शे अगाढ्य, वो डा इति तस्मिन्नेव सूत्रे। हाँ, सुपां सुलुक् पूर्वसवर्ण शे इयाट् इयाच न तत्र नास्ति, अन्यस्मात् वैदिकं किमपि सूत्रं स्यात् तत्र डादेशः भवति। अग्निशब्दस्य डादेशो भवति, इकारस्य टि भागस्य लोपः भवति, आकारः तिष्ठति अत्र अग्ना इति। अग्ना इति कस्मिन् अर्थे? अग्ना, अग्नौ इत्यस्मिन् अर्थे अग्ना इति रूपम्। सप्तम्यर्थे अग्नौ इत्यस्मिन् अर्थे सप्तम्यर्थे अग्ना इति रूपम्। सप्तम्यर्थे विद्यमानं पदं यद् भवति, सप्तम्यर्थे विद्यमानं यत् शब्दरूपं तस्य प्रगृह्यसंज्ञा भवति इति सूत्रार्थः स्यात् यदि अत्र ईदूतौ इति न स्यात्। ईदूतौ इति पदं नास्ति, सप्तम्यर्थे प्रगृह्यसंज्ञा भवति इति सूत्रार्थः। तदा प्रियः सूर्ये
प्रियो अग्ना भवति इत्यादौ तत्रापि अग्ना इति आकारान्तस्य शब्दस्यापि सप्तम्यर्थे विद्यमानं वर्तते इति कृत्वा प्रकृतिसंज्ञा प्राप्नोति। तेन यदा पदकाराः अग्ना इति कुर्वन्ति तदा विभज्य एव व्याख्यानं कुर्वन्ति। इष्यते कथम् अग्नेति इति। यदा अस्य पदकाराः प्रयोगं कुर्वन्ति प्रियः सूर्ये प्रियो अग्ना भवति इत्यस्य वाक्यस्य यदा पदकाराः पदं विभज्य पाठं कुर्वन्ति प्रियः इति सूर्ये इति प्रियो इति प्रियः इति अग्ना इति भवति इति एवं यदा पदकाराः पदं विभज्य पाठं कुर्वन्ति तदा अग्ना प्लस इति इत्यस्मिन् स्थिते किं भवति? प्रकृतिसंज्ञा प्राप्नोति। पृथक् पृथक् एव भवति। यदि ईदुते इति पदं नास्ति चेत् यदि ईदूतौ इति पदं नास्ति चेत् तदा अग्ना प्लस इति स्थिते सप्तम्यर्थे विद्यमानं पदम् इति कृत्वा तस्यापि प्रकृतिभावः प्राप्नोति। अग्ना इति प्राप्नोति। किम् इष्यते इति चेत् तत्र पदपाठे इति शब्दस्य परे इति शब्दे परे अग्नेति इति इष्यते। अग्ना इति प्राप्नोति। एतद् मा भूत् इत्येवमर्थं किं कृतं सूत्रकारेण ईदूतौ च इति पाठः कृतः। अवगतं वा? अग्निशब्दात् परस्याः सप्तम्याः डादेशः भवति। अत्र लुग्ना अस्ति, डादेशः भवति। एवं ईदूतौ च इति तु अपेक्षितं। सप्तमी इति पदं न स्यात्, अर्थे इत्येव स्यात्, अथवा ईदूतौ च इति एतदेव स्यात्। तर्हि किं स्यात्? धीति मति सुष्ठुति इति वाक्यं। धीति मति सुष्ठुति इति वेदे क्वचित् वर्तते। तस्य कुत्र स्थितमिदं वाक्यमिति न सम्यक् तत्र उपलब्धिस्थानं किम् इति न ज्ञायते। धीति मति सुष्ठुति इति तत्र धीत्या मत्या सुष्ठुत्या इति प्राप्ते तृतीया विभक्तेः लुग् जाता अत्र सुपांसु लुक् इति। धीति मति सुष्ठुति अथवा प्रायेण दीर्घः जायते, पूर्वसवर्णः दीर्घः इति। मति शब्दस्य मति, धीति शब्दस्य धीति, सुष्ठुति शब्दस्य सुष्ठुति इति। धीत्या मत्या सुष्ठुत्या इति प्राप्ते किं भवति? धीत्या मत्या सुष्ठुत्या इति प्राप्ते धीति मति सुष्ठुति इति भवति। इदानीं यदि अत्र सप्तमी इति न स्यात् तृतीयार्थेपि प्रकृतिसंज्ञा प्राप्नोति। ईदूतौ ईदूतौ ईकारान्तम् ऊकारान्तं शब्दरूपं किं भवति? प्रकृतिसंज्ञं भवति इति। इदानीं धीति ईकारान्तं पदं वर्तते, तस्य प्रकृतिसंज्ञा प्राप्नोति। यस्मिन् कस्मिन् वा अर्थे भवतु तत्पदम्। ईकारान्तं पदं सप्तम्यर्थे विद्यमानं प्रकृतिसंज्ञं भवति इति सूत्रार्थः। परन्तु यदि सप्तमी इति पदं न स्यात् तर्हि धीति इति ईकारान्तस्य पदस्य अथवा ईकारान्तं शब्दरूपं प्रकृतिसंज्ञं भवति इति सूत्रार्थः सन् तद्धीतिमति सुष्ठुति इत्यत्रापि प्रकृतिभावः स्यात्। अवगतं वा? आम्। अग्रे अर्थग्रहणं किमर्थम्? अर्थग्रहणं किमर्थम्? को अर्थः स्यात्? ईदूतौ च सप्तम्यर्थे इत्यस्मिन् सूत्रे ईदूतौ च सप्तमी इति कुर्वन्तु। किमर्थं सप्तम्यर्थे इति कुर्वन्ति इति प्रश्नः। ईदूतौ च सप्तम्यर्थे इति किमर्थम्? ईदूतौ च सप्तमी इति एतावदेव अस्तु सूत्रं। किमर्थं सप्तम्यर्थे इति? अत्र इदम् अवधेयं। किम्? इदं सूत्रं कीदृशं सूत्रं? संज्ञाविधायकं सूत्रं खलु। संज्ञा विधीयते, प्रकृतिसंज्ञा विधीयते, संज्ञाविधिः वर्तते। प्रत्ययग्रहणं करोति सूत्रकारः। सप्तमी इति प्रत्ययस्य ग्रहणम्। ईदूतौ च सप्तमी
संज्ञाविधिः प्रत्ययग्रहणम् अत्र तदन्तविधिर्भवति वा? ईदूतौ भवति महोदय, भवति भवति वा? भवति। संज्ञाविधौ प्रत्ययग्रहणे तदन्तविधिः नास्ति, तदन्तविधिर्न भवति। इदमेव तत्र उक्तम्, ईदूदे द्विवचनं प्रगृह्यम् इत्यत्र। ईदूदेत् ईदाद्यन्तं यत् द्विवचनम् इत्युक्तं, न तु द्विवचनान्तम् इति। आम्, तत्र चत्वारः भेदाः दर्शिताः। पक्षः तत्र सञ्जाताः खलु। तत्र तेषां निरसनं कथं कृतम्? ईदाद्यन्तम् इति सम्भवति, द्विवचनान्तम् इति तु न भवति। कुतः? प्रत्ययग्रहणपरिभाषा संज्ञाविधौ न प्रवर्तते। अथवा संज्ञाविधौ प्रत्ययग्रहणे तदन्तविधिर्नास्ति, क्षम्यतां, तदन्तविधिर्न भवति। यत्र यत्र संज्ञाविधिर्भवति तत्र यदि प्रत्ययस्य ग्रहणं करोति सूत्रकारः, तत्र किं न भवति? तदन्तग्रहणं न भवति। इदानीं येषु उदाहरणेषु पश्यामः, कुत्र मामकी तनु इत्यादिषु। इदानीं मामकी तनु इत्यत्र सूत्रं संयोजयन्तु अथवा सूत्रं अत्र कथं प्रवर्तते? ईदूतौ सप्तमी, अर्थे इति पदं नास्ति, अर्थे इति पदं नास्ति, ईदूतौ च सप्तमी। ईदाद्यन्तम् ईकारान्तम् ऊकारान्तं च ईकारान्ता अथवा ऊकारान्ता या सप्तमी सा प्रगृह्यसंज्ञको भवति खलु सूत्रार्थः। या सप्तमी ईकारान्ता विद्यते, या च सप्तमी ऊकारान्ता विद्यते, तस्याः प्रगृह्यसंज्ञा भवति इति सूत्रार्थः। सुपांसुलुक् इति यदा ङीति सप्तम्याः लुक् भवति, प्रगृह्यसंज्ञा अस्ति वा इदानीं? इदानीं नास्ति। नास्ति, अतः न प्राप्नोति। लुका अपहारात् यदा लुक् भवति तदा ईकारान्ता सप्तमी नास्ति, ऊकारान्ता च सप्तमी नास्ति, अतः इदं सूत्रं न कुत्रापि प्रवर्तेत। अतः किं करोति सूत्रकारः? अर्थे इति पदं योजयति। अर्थपदस्य महिम्ना किं भवति? अत्र किं भवति? अर्थे इति शब्दस्य प्रयोगे किं भवति? सप्तमी मास्तु, सप्तम्याः अर्थः विद्यते वा? मामकी इत्यत्र द्योत्यते, सप्तमार्थं तु द्योत्यते अत्र। सप्तम्याः यः अर्थः विद्यते स तु अत्र द्योतितः एव भवति। यत् शिष्यते सः शिष्यमाणः किं भवति? लुप्तस्य अर्थस्य अभिधायको भवति। लुप्तः अर्थः कः? सप्तम्यर्थः। सः अर्थः सप्तम्याः लुक् जातः, अतः सप्तम्यर्थः लुप्तः। यः शिष्यमाणः भवति सः लुप्तार्थस्य अभिधायको भवति। इदानीं मामकी इति यः शिष्यते सः लुप्तार्थस्य सप्तम्यर्थस्य अभिधायको भवति, मामकी इति शब्दः। इदानीं मामकी इत्यत्र सप्तम्यर्थः विद्यते, सप्तमी तु नास्ति। सप्तम्यर्थे विद्यमानम् ईकारान्तं पदं सर्वम् इदानीं संगच्छते खलु मामकी इत्यत्र। यदि अर्थे इति पदं न स्यात्, ईदूतौ च सप्तमी इत्येव स्यात्, तदा किं स्यात्? सप्तमी इत्यस्यैव संज्ञा भवति। सप्तमी इति ङी इति विभक्तेरेव संज्ञा भवति, न तु सप्तम्यन्तस्य मामकी इत्यस्य। अवगतं वा? लास्ट पॉइंट नॉट सप्तम्यन्तं सप्तमी अन्ते अन्ते वर्तते, नाम अन्ते इत्युक्ते अत्र अवयवभूतः तिष्ठति इत्यर्थः। प्रत्यय वा? सप्तमी नास्ति, सप्तम्याः लुक् जायते, परन्तु लुकालुप्ते अपि किं भवति? सप्तम्यन्तं पदम् इति वक्तुं शक्यते,
प्रत्ययलोपे प्रत्ययलक्षणमिति न्यायेन वक्तुं शक्यते वा? आम्। एवं सप्तम्यन्तं पदं मामकी इति। परन्तु सप्तम्यन्तस्य संज्ञा नास्ति यदि अर्थे इति पदस्य प्रयोगः न स्यात्। किं भवति? ईदूतौ या सप्तमी तस्य संज्ञा भवति। ईकारान्ता या सप्तमी ऊकारान्ता च या सप्तमी तस्य प्रगृह्य संज्ञा भवति इति उच्यते चेत् तदा यदा लुक् भवति अत्र मामकी ङी इत्यत्र यदा ङी इत्यस्य लुक् भवति तदा सप्तम्याः संज्ञा अत्र सप्तमी नास्ति। सप्तमी नास्ति इति कारणेन मामकी इति सप्तम्यर्थः भवतु नाम, परन्तु संज्ञा तावत् ङी इति सप्तम्याः एव इति कृत्वा मामकी तनु इत्यादिषु इदं सूत्रं न प्रवर्तेत। अर्थे पुनः उच्यमाने अर्थे इति पदस्य उच्चारणं यदा भवति सूत्रे सप्तम्यर्थे इति तदा भवतु वा मा वा भवतु सप्तमी अर्थः विद्यते इति कारणेन तत्र इदं सूत्रं प्रवर्तते। ईदूतौ च सप्तमी इति एतदेव सूत्रं स्यात्। ये इतना ही सूत्र होता तो प्रत्यय ग्रहण संज्ञा विधो प्रत्यय ग्रहणे तदंत विधिर्नास्ति इस परिभाषा के होते हुए सप्तम्यंतम ये अर्थ नहीं मिलता। ईकारांत उकारांत जो सप्तमी है उस सप्तमी को ही प्रगृह्य संज्ञा होगी। वो सप्तमी जो है यहाँ पर वो लुप्त हो चुकी है। ईकारांत जो है वो सप्तमी नहीं है, जो सप्तमी है वो उसका प्रयोग नहीं हो रहा है नी का। तो ये सूत्र जो है यहाँ पर आता जरूर, परंतु वो देखता है कि यहाँ पर ईकारांतम पदम विद्यते परंतु सप्तमी नास्ति। संज्ञा कुत्र भवति अथवा कस्य संज्ञा भवति इति चेत् सप्तम्याः संज्ञा भवति। सप्तमी तु इदानीं लुप्ता जाता। अतः अत्र मामकी इत्यत्र इयं संज्ञा न भवति, प्रगृह्य संज्ञा न भवति, कुर्वन्तु यथेष्टम् इति कृत्वा गच्छति। अर्थे इस शब्द का अगर प्रयोग हम करेंगे ईदूतो च सप्तम्यर्थे, इस अर्थे शब्द का प्रयोग करने से क्या होगा? अब मामकी इस शब्द में सप्तमी का अर्थ जरूर है परंतु सप्तमी का प्रयोग नहीं है। जो लुप्त हो जाता है, लुप्त होने के बाद जो लुप्त हुआ जो अर्थ है वो अर्थ कहाँ जाएगा? वो किसके द्वारा संबोधित होगा? वो या प्रकट होगा? जो शिष्यमाण शब्द है। दो शब्द यहाँ पर आए थे, मामकी और ङी, एक प्रातिपदिक और ये विभक्ति। इन दो के होते हुए मामकी का अपना एक अर्थ होता था और ङी जो सप्तमी है उसका भी अपना अधिकरण आदि अर्थ होते थे। ये दोनों शब्द जो हैं दो दो अर्थों को संबोधित कर रहे थे या द्योतन कर रहे थे। तो उसमें एक शब्द का अपहरण हो गया लुक के द्वारा। शब्द तो अपहृत हो गया परंतु उसका जो अर्थ है वो किसके द्वारा द्योतन हो? कहते हैं जो शिष्यमाण है। जो मामकी जो शब्द जो शिष्य है, अवशिष्ट है, वो जो शब्द है, जो शिष्यमाण शब्द है, वो लुप्यमान जो लुप्त हुआ जो अर्थ है उस अर्थ का अभिधायक होगा। उस अर्थ को ये मामकी शब्द ही कहेगा। जो ङी का जो सप्तमी का जो अर्थ है वो अब मामकी शब्द के द्वारा ही द्योतन किया जाएगा। तो मामकी ये जो शब्द है ये मम इयम ये अर्थ को भी कहेगा और ये साथ साथ सप्तमी का अर्थ को भी कहेगा। हाँ, तो ये सूत्र जो है, हाँ अवगतम वा? हाँ, तो एवं च मामकी इत्यत्र सप्तम्यर्थः विद्यते, सप्तमी यद्यपि नास्ति तत्रापि इदं सूत्रं प्रवर्तते। अवगतं वा? एतदपेक्षते। अतः अत्र सूत्रकारः किं करोति? ईदूतौ च सप्तमी इति अनुक्त्वा सप्तम्यर्थे इति वदति। यदि अर्थे इति पदं न स्यात्, सप्तम्यर्थे इति न स्यात्, तर्हि किं स्यात्? वाप्यश्वः नद्यातिः इत्यादिषु अपि प्रगृह्यसंज्ञा स्यात्। वापी प्लस अश्वः वाप्यश्वः, नदी प्लस आतिः नद्यातिः,
अत्र सप्तमी आसीत्, समासः जातः सुपो धातु प्रातिपदिकयोः इति लुक्। लुकि सति सप्तमी अपि नास्ति, अर्थोपि नास्ति। अथवा सप्तमी वर्तते इति वा? सप्तमी अर्थग्रहणं किमर्थं? वाप्यश्वः नद्यातिः। पश्यामः पश्यामः एकं निमिषम्। तत्रापि मामकी इत्यत्रापि सुब्लुक् भवति किल महोदय? अत्रापि सुपप्रातिपदिकयोः इति सुब्लुक्। वदामि। इदम् उदाहरणं मामकी इति। प्रत्युदाहरणं किं? वाप्यश्वः इति। मामकी इत्यत्रापि सुपांसुलुक् इति लुक् जायते। वापी प्लस् अश्वः, वापी ङी प्लस् अश्वः सु। अत्रापि समासः जायते सुपो धातु प्रातिपदिकयोः इति सुपां लुक् भवति। एतत्तु समानम् उभयोरपि। मामकी इत्यत्रापि सुब्लुक्, वाप्यश्वः इत्यत्रापि सुब्लुक्। एतत् उभयोः समानं। परम् अर्थः कुत्र वर्तते? अर्थः अत्र वर्तते वाप्यश्वः इत्यत्र नास्ति सप्तम्यर्थः। कथम् इति पश्यामः। अत्र मामकी इत्यत्र वाक्यं वर्तते। मामकी इति एकं पदं, तनु इति अपरं पदम्। अस्मिन् वाक्ये तत् शब्दम् असंस्पृष्टं वर्तते। अन्यस्मिन् अर्थे असङ्क्रान्तं वर्तते। मामक्याम् इत्यस्मिन् अर्थे मामकी इति शब्दप्रयोगः। परं वाप्यश्वः इत्यत्र कथं भवति? समासः जायते। समासः किं करोति? समसनं समासः। किं किं जायते अत्र? शब्दद्वयं यदासीत् तद् इदानीम् एकं जायते खलु? एकीभवनं समासः। अनेकानां शब्दानाम् एकीभवनं यद्भवति तद् समासः। अर्थस्य का गतिः तर्हि? राज्ञः पुरुषः इति शब्दद्वयम् आसीत् वाक्ये। इदानीं राजपुरुषः इति जायते। एवं वा? इदानीं राजपुरुषः इति जातः। अत्र अर्थस्य का गतिः? राजशब्दः राज्ञः इति षष्ठ्यर्थं वदति वा? पुरुषशब्दः केवलस्य पुरुषस्य अर्थं वदति वा? वाक्ये तावत् तथा आसीत्। राज्ञः इत्युक्ते राजसम्बन्धी इत्यर्थः। पुरुषः इत्युक्ते पुरुषः एकवचनान्तः पुरुषः इति एवम् अर्थः तस्य पुरुषशब्दस्यापि आसीत्। पृथक् पृथक् आसीत्। इदानीं समासे जाते राजपुरुषः इति जाते षष्ठ्यर्थः कुत्र सङ्क्रान्तः? इदानीं पुरुषशब्दार्थे सङ्क्रान्तः। अवगतं वा? अवगतं महोदय। इदानीं षष्ठ्यर्थः वाक्ये कथमासीत्? तस्मिन्नेव पदे आसीत्। राजसम्बन्धी इति तस्मिन्नेव प्रातिपदिके तस्य षष्ठ्यर्थस्य संयोगः सर्वं तत्रैव आसीत्। अन्यत्र उपसङ्क्रान्तं नासीत्। राजपुरुषः इति यदा वदामः, समासः यदा भवति तदा स षष्ठ्यर्थः अन्यस्मिन् नाम प्रधाने अर्थे उपसङ्क्रान्तो भवति। तमनुगच्छति, स अर्थः प्रधानपदार्थम् अनुगच्छति। तत्र राजशब्दस्य पृथक् अर्थवत्ता नास्ति। पुरुषसम्बन्धित्वं तस्य भवति। अवगतं वा? षष्ठ्यर्थः तत्र न विद्यते, अन्यत्र उपसङ्क्रान्तः वर्तते। संसृष्टार्थः भवति समस्ते पदे। वाक्ये तावत् कथं भवति? असंसृष्टो भवति, केवलः भवति। अवगतं वा? तादृशः मामकी इत्यत्र अर्थः कथं विद्यते इति चेत् तत्र असंस्पृष्टः वर्तते, अन्यस्मिन् अर्थे असङ्क्रान्तः विद्यते मामकी इत्यत्र।
वाप्यश्वः इत्यत्र कथमस्ति इत्यत्र सप्तमी तु आसीत्, परम् इदानीं सप्तम्यर्थः इदानीं नास्ति तस्य वापि इत्यस्य। स अर्थः अश्वः इत्यस्मिन् प्रधाने पदार्थे सङ्क्रान्तः विद्यते। पश्यामः वाप्याम् अश्वः वाप्यश्वः, वाप्याम् अश्वः वाप्यश्वः संज्ञायाम् इति सूत्रं वर्तते। द्वितीये अध्याये प्रथमे पादे 3+40 तत्तमं सूत्रम्। सप्तमी शौण्डैः सिद्धशुष्कपक्वबन्धैश्च ध्वांशेण क्षेपे कृत्ये ऋणे संज्ञायाम् इति क्रमः। सप्तमी शौण्डैः सिद्धशुष्कपक्वबन्धैश्च ध्वांशेण क्षेपे कृत्ये ऋणे संज्ञायाम्। संज्ञायाम् किं भवति? अत्र समासो भवति। वाप्याम् अश्वः वाप्यश्वः। वापि इति तडागस्य नाम, तडागसदृशस्य स्थलस्य नाम। तत्र यो अश्वः विद्यते तस्य संज्ञा कस्यचित् प्राणिनः संज्ञायम् वाप्यश्वः इति। वाप्याम् अश्वः वाप्यश्वः इति सप्तमी समासः। इदानीं स एव प्रश्नः क्रियते, अथ क्रियमाणेऽपि अर्थग्रहणे कस्मादत्र न भवति? अस्ति हि अत्रापि सप्तम्यर्थः। वाप्याम् अश्वः वाप्यश्वः सप्तम्याः श्रवणं नास्ति, परन्तु अर्थः विद्यते खलु इति पृच्छकः मामकी इतिवत् अत्रापि इति मत्वा पृच्छति। मामकी इत्यत्र यथा सप्तमी नास्ति परम् अर्थः विद्यते, एवं वाप्यश्वः इत्यत्रापि वापि इत्यत्र वाप्याम् इत्यस्मिन् अर्थे वापि इति पदः इति पदं तस्य ईकारस्य सप्तम्यर्थबोधकत्वम् अस्ति इति मनसि निधाय पृच्छति। अथ क्रियमाणेऽपि अर्थग्रहणे कस्मादत्र न भवति प्रगृह्यसंज्ञा? अस्ति हि अत्रापि सप्तम्यर्थः इति पृच्छकः पृच्छति। तस्य समाधानं किम् उच्यते? जहत्स्वार्थावृत्तिः इति पक्षे समासस्यैव अर्थवत्वं पूर्वोत्तरपदयोः वर्णवद् आनर्थक्यम् इति सप्तम्यर्थो नास्ति। अजहत्स्वार्थावृत्तिरिति पक्षे वृत्तौ उपसर्जनपदं न स्वार्थमात्रे पर्यवस्यति, किन्तु तत्संसृष्टे प्रधानार्थे इति। एतदुभयं जहत्स्वार्थावृत्तिः अजहत्स्वार्थावृत्तिः इति पक्षद्वयं वर्तते समासे। श्रुतं वा पूर्वं? समासप्रकरणे आदौ समर्थः पदविधिः इत्यत्र समासः किं भवति? तत्र समासस्य वृत्तिः समासवृत्तिः इति प्रयोगः भवति। जहत्स्वार्थावृत्तिः अजहत्स्वार्थावृत्तिः। जहत् इत्यस्य को अर्थः? त्यजति इति। त्यजति। जहत् स्वार्थः। इयं वृत्तिः कथं वर्तते इति चेत् स्वार्थः त्यक्तः भवति। स्वस्य अर्थः पदस्य यः स्वार्थः भवति स अर्थः त्यक्तो भवति। तादृशी इयं वृत्तिः जहत्स्वार्था यत्र स्व अर्थः त्यक्तो भवति। इत्युक्ते इदानीं राजपुरुषः इति उच्यते। राजपुरुषः इति वृत्तिः। अत्र वर्तिपदार्थाः के? राजन् पुरुष इति खलु? राज्ञः पुरुषः एवं वा? राज्ञः पुरुषः इति पूर्वपदं राज्ञः, उत्तरपदं पुरुषः इति खलु? वाक्ये एवमासीत्। इदानीं समासे जाते समासवृत्तिः, समासः इति वृत्तिः। तत्र किं भवति? राजपुरुषः इत्यस्मिन् पदे, राजपुरुषः इति समस्ते पदे पूर्व उत्तरपदयोः अर्थः जहत् भवति, त्यक्तो भवति। अन्यः एव अर्थः कश्चित् राजसम्बन्धी पुरुषः इति कश्चित् अन्य एव अर्थः तस्मात् भवति। अवगतं वा? तर्हि
अनयोः पदयोः पूर्वोत्तरयोः पदयोः कः अर्थः इति चेत् अनर्थकः, वर्णवत् अनर्थकः। यदि वदामः रामः इति पदं, रामः इति पदस्य कः अर्थः? दाशरथी रामः इत्यस्य को अर्थः? दशरथस्य कुमारः रामः खलु। अस्मिन् पदे रामः इत्यस्मिन् पदे रेफस्य कः अर्थः? न किमपि अर्थः। आकारस्य कः अर्थः? न किमपि। मकारस्य को अर्थः? न किमपि। एवं वर्णानाम् आनर्थक्यं पदे अस्ति वा? एवम् आम् आम् आम्। एकस्मिन् पदे वर्णानाम् आनर्थक्यं, समुदितस्य पदस्य अर्थः विद्यते। अनर्थकानां वर्णानां समुदायः, परं स समुदायः सार्थको भवति। रामः इत्यस्य अर्थः विद्यते, परन्तु रामपदान्तर्गतस्य वर्णस्य, रेफस्य, आकारस्य तस्य कोऽपि अर्थः नास्ति। एवं वा? एवमेव समासे अपि भवति। समासे राजपुरुषः इति समासः, समस्तं पदं राजपुरुषः। राजपुरुषः इति समस्तपदस्य अर्थः विद्यते, परन्तु तस्य अवयवभूतस्य राज अथवा पुरुष इति अनयोः पदयोः कः अर्थः इति चेत् तस्य कोऽपि अर्थः नास्ति। वर्णवत् अनर्थक्यं तस्य इति। अवगतं वा? अतः अत्र जहत् अर्थः एव नास्ति। जहत् स्वार्थः, जहत् त्यक्तः अर्थः। तर्हि समुदायस्य एव अर्थः, राजपुरुष इति सर्वस्य सम्पूर्णस्य समुदायस्य अर्थः विद्यते। अस्मिन् पक्षे जहत् स्वार्था वृत्तिः इत्यस्मिन् पक्षे यदि वाप्यश्वः इति पदं पश्यामः, अत्र सप्तम्यर्थः विद्यते वा? कुतः? यदा समस्तं पदं भवति तदा समस्ते पदे वर्तिपदानाम् अर्थः नास्ति, जहत् स्वार्था वृत्तिः इत्यस्मिन् पक्षे। समुदितस्य पदस्य वाप्यश्वः इत्यस्य कः अर्थः इति चेत् संज्ञा, यस्य कस्यचित् पशोः संज्ञा, नाम किमपि, यस्य कस्यचित् पशोः नाम तत् वाप्यश्वः इति नाम। स्वार्थः वाप्याम् इति स्वार्थः, अश्वः इति यः स्वार्थः आसीत् सः अर्थः त्यक्तः। इदानीं सप्तम्यर्थः नास्ति, अस्ति वा? एवं सप्तमी आसीत्, परम् इदानीं सप्तम्यर्थः नास्ति। अतः प्रत्युदाहरणं वाप्यश्वः, अत्र सन्धिकार्यं भवति, न तु वापी अश्वः इति। अवगतं वा? आम् महोदय। जहत् स्वार्थावृत्तिपक्षे एवम्। अजहत् स्वार्थावृत्तिः इति अपरः पक्षः। एवं न, जहत् स्वार्थावृत्तिः इति यथा पक्षः वर्तते, एवम् अजहत् स्वार्थावृत्तिरपि वर्तते। वृत्तिः कीदृशा भवति इति चेत् स्वार्थं न त्यजति, स्वमर्थं न त्यजति। यदि राजपुरुषः इत्युच्यते, तत्र राजशब्दस्यापि न कश्चिदर्थः, पुरुषशब्दस्यापि न कश्चिदर्थः इति चेत् राजपुरुषपदेन अन्यः कश्चिदर्थः भासेत। तथा भवति वा? राजपुरुषः इति शब्दस्य प्रयोगे राजसम्बन्धी पुरुषः इत्यस्य एव अर्थस्य बोधनं भवति खलु। अन्यस्य कस्यचित् पुरुषस्य, रामस्य, कृष्णस्य बोधनं भवति वा? तथा घटस्य बोधनं भवति वा? राजपुरुषशब्दस्य प्रयोगे सति अन्यः एव कश्चिदर्थः भासते, स्वमर्थः स्वार्थः तावत् त्यक्तः, अन्य एव कश्चिदर्थः भासते इति कृत्वा घटपटादीनां भानं भवति वा राजपुरुषप्रयोगे? न भवति। राजसम्बन्धी पुरुषस्य एव भानं भवति बुद्धौ। इत्युक्ते सर्वथा अर्थत्यागः नास्ति इति भासते खलु। 100% निरर्थः इति नास्ति तथा। अतः अयमपि पक्षः साधु। अजहत् स्वार्था वृत्तिः, स्वमर्थं न त्यजति।
अस्मिन् पक्षे किं भवति यत् पदं प्रधानं पदमेकम् अप्रधानं पदम् इति अपरं खलु समासः आम् तथा भवति खलु आम् राजपुरुषः इत्यत्र प्रधानं पदं किं पुरुषः पुरुषः अप्रधानं पदं किं राज राजा एवम् उपसर्जनं भवति खलु अप्रधानम् उपसर्जनम् इत्युक्ते अप्रधानं तत्र किं भवति वृत्तौ उपसर्जनं पदम् अप्रधानं पदं किं भवति स्वार्थमात्रे पर्यवस्यति न स्वार्थमात्रे पर्यवस्यति किन्तु तत् संसृष्टे प्रधाने अर्थे तस्य स्वार्थः किञ्चित् भवति परन्तु तस्य प्रधानो अर्थः कः भवति पुरुषः मुख्यार्थ प्रधानपदार्थे संसृष्टो भवति तत्र उपसङ्क्रान्तं भवति राजसम्बन्धी इति एतावदेव अर्थः नास्ति राज इत्यस्य राजसम्बन्धी पुरुषः इत्येव अर्थः तस्य राजशब्दस्य अयं पुरुषः राजसम्बन्धी इति यदा वाक्यं पृथक् पृथक् भवति राज्ञः पुरुषः इति तत्र राज्ञः इत्यस्य साक्षात् सम्बन्धो अर्थः पुरुषशब्देन असंसृष्टः भवति राजसम्बन्धी इति यदा समस्तं पदं भवति तदा किं भवति अयं षष्ट्यर्थः तस्मिन् पुरुषे प्रधाने अर्थे उपसंसृष्टो भवति अथवा आङ्ग्लभाषायाम् अटैच्ड् भवति अवगतं वा तेन केवलं षष्ट्यर्थः अस्ति इति वक्तुं न शक्यते राजपुरुषः इत्यत्र एवमेव वाप्यश्वः इत्यत्रापि सप्तम्यर्थः पृथक् केवलः भवति इति वक्तुं न शक्यते अन्यार्थ असंसृष्टः इति वक्तुं न शक्यते प्रधानार्थ संसृष्टः भवति अत्र अश्वशब्देन सह संसृष्टम् अर्थं वापि इत्यत्र सप्तमी वदति अवगतं वा आं महोदय एवम् उभयपक्षे अपि किं भवति वाप्यश्वः इत्यत्र अर्थः नास्ति सप्तम्याः जहत्स्वार्थावृत्ति इति पक्षे तावत् अर्थः सर्वथा नास्ति अजहत्स्वार्थावृत्ति इति पक्षे अर्धत्स्वार्थावृत्तिः इत्यस्मिन् पक्षे अपि अर्थः अन्यार्थम् उपसङ्क्रान्तः भवति अतः साक्षात् सप्तम्यर्थः नास्ति अतः अत्र मामकी इत्यत्र तु सुप्लुक् भवति सुप्लुकि सति अपि सप्तम्यर्थः असंसृष्टः पृथक् भासते तत्र परन्तु वाप्यश्वः इत्यत्र तथा नास्ति अतः पदमञ्जरीकारः एवं वदति अर्थग्रहणे क्रियमाणे अर्थग्रहणसामर्थ्यात् यावान् एव अर्थः सप्तम्यन्तेन अभिधीयते कीदृशः सः केवलः असंसृष्टरूपः सप्तम्यर्थः तस्यैव ग्रहणम् इति संसृष्टे अथवा समासे न भविष्यति समासे किं भवति अकेवलः संसृष्टः भवति केवलः सप्तम्याः अर्थः समासे न भवति केवलः सप्तम्यर्थः समासे न भवति केवलः असंसृष्टरूपः अपि न भवति सः संसृष्टरूपो भवति अन्यस्मिन् अर्थे प्रधाने अर्थे संसृष्टो भवति अतः अत्र अर्थग्रहणम् अवश्यं करणीयं नो चेत् वाप्यश्वः इत्यत्रापि तस्य प्रगृहसंज्ञायाः प्रसक्तिर्जायेत अवगतं वा पुनः एकवारं श्रोतव्यं महोदय रेकार्डिंग् अवश्यम् अवश्यं शृण्वन्तु अवश्यं शृण्वन्तु भवतु अत्र विलम्बः जातः अत्र समापयामः अग्रिमकक्षा तावत् अग्रिमबुधवासरे भविष्यति अग्रिमकक्षा